एकोनत्रिंशः सर्गः शुभनिमित्तानि। तथा गतां तां व्यथितामनिन्दितां व्यपेतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रिया जुष्टमिवोपजीविनः तस्याशुभं वाममराणपक्ष्म राजीवृतं कृष्णविशालशुक्लं प्रास्पन्दतैकं नयनं सुकेश्याः मीनाहतं पद्ममिवाभिताम्रं भुजश्च चार्वञ्चितवृत्तपीनः परार्ध्यकालागरुचन्दनार्हः अनुत्तमेनाध्युषितप्रियेण चिरेण वामसमवेपताशु गजेन्द्रहस्तप्रतिमश्च पीनः तयोर्द्वयो संहतयो सुजातः प्रस्पन्दमानः पुनरूरुरस्य रामं पुरस्तात् स्थितमाचचक्षे शुभं पुनर्हेम समानवर्णम् ईषद्रजोध्वस्तमिवामलाक्ष्याः वासस्थिताया शिखराग्रदत्याः किञ्चित् परिश्रंसत चारुगात्र्याः एतैर्निमित्तैरपरैश्च शुभ्रूः सम्बोधिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रणष्टम् वर्षेण बीजं प्रतिसञ्जहर्ष तस्या पुनर्बिम्बफलोपमोष्टम् स्वच्छिब्रुके शान्तमराळपक्ष्म वक्त्रब्बभासे सितशुक्लदंष्ट्रम् राहोर्मुखाच्चन्द्र इव प्रमुक्तः सावीतशोका व्यपनीततन्द्री शान्तज्वरा हर्षविवृद्धसत्त्वा अशोभतार्या वदनेन शुक्ले सीतांशुना रात्रिरिवोदितेन। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे एकोनत्रिंशत् सर्गः।